श्री आदिवाराहि स्तोत्रम् नमोस्तु देवि वाराही जयंकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवति प्रिये जयक्रोडास्तु वाराही देवी त्वं च नमाम्यहं जयवाराहि विश्वेशी मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वाम् अन्दे अन्दिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरीन नमः नमस्तम्बिनि स्तम्बे त्वां जृम्बे जृम्बिनि ते नमः रुन्दे रुन्दिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्वो वन्दे त्वां जिह्वास्तम्भकारिणी स्तम्भनं कुरुशत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वश्यं च कुरुते योग्नौ वाचात्मिके नमः टचतुष्टयरूपे त्वां शरणं सर्वदा भजे होमात्मिके फड्रूपेण जय आद्यानने शिवे देहि मे सकलान् कामान् वाराहि जगदीश्वरी नमस्तुभ्यं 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 नमो नमः इदमाद्याननास्तोत्रं सर्वपापविनाशनं पटेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा लभन्ते शत्रुवो नाशं दुःखरोगापमृत्यवः महादायुष्यमाप्नोति अलक्ष्मीर्नाशयाप्नुयात् इति श्री आदिवाराहीस्तोत्रं सम्पूर्णम् श्रीमात्रे नमः